अमन्त्रमक्षरं नास्ति नास्ति मूलमनौषधम् अयोग्यः पुरुषो नास्ति योजकस्तत्र दुर्लभः अमन्त्रमक्षरं नास्ति नास्ति मूलमनौषधम् अयोग्यः पुरुषो नास्ति योजकस्तत्र दुर्लभः अयं निजः परो वेति गणना लघुचेतसाम् उदारचरितानां तु वसुधैव कुटुम्बकम् अयं निजः परो वेति गणना लघुचेतसाम् उदारचरितानां तु वसुधैव कुटुम्बकम् नाभिषेको न संस्कारः सिंहस्य क्रियते वने विक्रमार्जितसत्त्वस्य स्वयमेव मृगेन्द्रता नाभिषेको न संस्कारः सिंहस्य क्रियते वने विक्रमार्जितसत्त्वस्य स्वयमेव मृगेन्द्रता उद्यमस्साहसं धैर्यं बुद्धिशक्तिः पराक्रमः षडेते यत्र वर्तन्ते तत्र देवः सहायकृत् उद्यमस्साहसं धैर्यं बुद्धिशक्तिः पराक्रमः षडेते यत्र वर्तन्ते तत्र देवः सहायकृत् जलबिन्दुनिपातेन क्रमशः पूर्यते घटः सक्रमः सर्वविद्यानां धर्मस्य च धनस्य च जलबिन्दुनिपातेन क्रमशः पूर्यते घटः सक्रमः सर्वविद्यानां धर्मस्य च धनस्य च उद्यमेन हि सिद्ध्यन्ति कार्याणि न मनोरथैः न हि सुप्तस्य सिंहस्य प्रविशन्ति मुखे मृगाः उद्यमेन हि सिद्ध्यन्ति कार्याणि न मनोरथैः न हि सुप्तस्य सिंहस्य प्रविशन्ति मुखे मृगाः विदेशेषु धनं विद्या व्यसनेषु धनं मतिः परलोके धनं धर्मः शीलं सर्वत्र वै धनम् विदेशेषु धनं विद्या व्यसनेषु धनं मतिः परलोके धनं धर्मः शीलं सर्वत्र वै धनम् अलसस्य कुतो विद्या अविद्यस्य कुतो धनम् अधनस्य कुतो मित्रम् अमित्रस्य कुतः सुखम् अलसस्य कुतो विद्या अविद्यस्य कुतो धनम् अधनस्य कुतो मित्रम् अमित्रस्य कुतः सुखम् शैले शैलेन माणिक्यम् मौक्तिकं न गजे गजे साधवो न हि सर्वत्र चन्दनं न वने वने शैले शैलेन माणिक्यं मौक्तिकं न गजे गजे साधवो न हि सर्वत्र चन्दनं न वने वने अन्नदानं महद्दानं विद्यादानमतः परम् अन्नेन क्षणिका तृप्तिर् यावज्जीवं च विद्यया अन्नदानं महद्दानं विद्यादानमतः परम् अन्नेन क्षणिका तृप्तिर् यावज्जीवं च विद्यया